अखिल जगत् परिपालनाय नाशाय च शुभभयस्य मतिं करोतु स्वाहा। या श्री स्वयं सुकृतिनां भुवनेश्वरलक्ष्मीः पापात्मनां कृतधियां हृदयेषु बुद्धिः श्रद्धा सदाङ्कुलजनप्रभवस्य लज्जा तान्त्वान्नतास्म परिपालय देहि विश्वं स्वाहा। किं वर्णयाम तव रूपमचिन्त्यमेतत् किञ्चाति वीर्यमसुरक्षयकारि भूरि किञ्चाहवेषु चरितानि तवाद्भुतानि सर्वेषु देव्यसु तदेवगणादिके हतैर्जगदुपैति सुखं तथैते कुर्वन्तु नामादकाय चिराय पापं सङ्ग्राममृत्युमधिगम्य दिवं प्रयान्तु मत्वेति नूनमहितान् विनिहंसि देवि स्वाहा। दृष्ट्वैव किन्न भवति प्रकरोति भस्म सर्वासुरानर्षयत्प्रहिणो हि शस्त्रम् प्रभानिकरविस्फुरणैस्तथोग्रैः शूलाग्रकान्तिनिवहेन दुषोऽसुरवृत्तशमनं तव देवि शीलम् रूपं तदैव तवितुल्यतुल्यमन्ये वीर्यं च हन्तृहुतदेव पराक्रमाणाम् वीरिष्वप्रकटितेव दयात्तजेत्थं स्वाहा। केनोपमा भवतु ते अस्य पराक्रमस्य సమర్పించడానికి వారికి వారి కుటుంబ సభ్యులకు సమాన హక్కులు ఉండాలి సమర్థంగా स्वाहा।